नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम्। कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम्। सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम्। कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम्। नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम्। मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम्। छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम्। दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम्। यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवेशं तं नमामि शनैश्चरम्। भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम्। कालदेवं महाशक्तिं सर्वदोषविनाशकं सर्वपीडाहरं देवं तं नमामि शनैश्चरम्। नीलमाल्यधरं देवं भक्ताभीष्टफलप्रदं सर्वकष्टनिवारणं तं नमामि शनैश्चरम्। सर्वरोगहरं देवं आयुर्बलं प्रदायकं धनधान्यप्रदं नित्यं तं नमामि शनैश्चरम्। पापक्षयं करं देवं शुभफलप्रदायकं भयशोकविनाशाय तं नमामि शनैश्चरम्। सर्वबाधाविनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम्। कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम्। दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम्। नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम्। सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम्। नीलवर्णं महातेजं भक्तानुग्रहकारकं सर्वकष्टहरं
कर्तारं तं नमामि शनैश्चरम् कर्मफलप्रदं नित्यं न्यायकारी दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम् दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवम् मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलगण्डधरं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम् नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम् मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम् छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम् दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवे
शनेशं तं नमामि शनैश्चरम् भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम् कालदेवं महाशक्तिं सर्वदोषविनाशकं सर्वपीडाहरं देवं तं नमामि शनैश्चरम् नीलमाल्यधरं देवं भक्ताभीष्टफलप्रदं सर्वकष्टनिवारणं तं नमामि शनैश्चरम् सर्वरोगहरं देवं आयुर्बलं प्रदायकं धनधान्यप्रदं नित्यं तं नमामि शनैश्चरम् पापक्षयं करं देवं शुभफलप्रदायकं भयशोकविनाशाय तं नमामि शनैश्चरम् सर्वबाधाविनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम् दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम् नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम् सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम् नीलवर्णं महातेजं भक्तानुग्रहकारकं सर्वकष्टहरं देवं तं नमामि शनैश्चरम् सर्वभयहरं देवं सर्वसम्पत्तिदायकं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम् कर्मफलप्रदं नित्यं न्यायकारि दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम् दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलगण्डधरं देवं
नमामि शनैश्चरम् नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम् नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम् मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम् छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम् दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवेशं तं नमामि शनैश्चरम् भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम् कालदेवं महाशक्तिं सर्वदोषविनाशकं सर्वपीडाहरं देवं तं नमामि शनैश्चरम् नीलमाल्यधरं देवं भक्ताभीष्टफलप्रदं सर्वकष्टनिवारणं तं नमामि शनैश्चरम् सर्वरोगहरं देवं आयुर्बलं प्रदायकं धनधान्यप्रदं नित्यं तं नमामि शनैश्चरम् पापक्षयं करं देवं शुभफलप्रदायकं भयशोकविनाशाय तं नमामि शनैश्चरम् सर्वबाधाविनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम् दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम् नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम् सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम् नीलवर्णं महातेजं भक्तानुग्रहकारकं सर्वकष्टहरं देवं तं नमामि शनैश्चरम् सर्वभयहरं देवं सर्वसम्पत्तिदायकं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम्
नमामि कर्मफलप्रदं नित्यं न्यायकारी दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम् दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलगण्डधरं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम् नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम् मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम् छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम् दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवेशं तं नमामि
नमामि शनैश्चरम् भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम् कालदेवं महाशक्तिं सर्वदोषविनाशकं सर्वपीडाहरं देवं तं नमामि शनैश्चरम् नीलमाल्यधरं देवं भक्ताभीष्टफलप्रदं सर्वकष्टनिवारणं तं नमामि शनैश्चरम् सर्वरोगहरं देवं आयुर्बलं प्रदायकं धनधान्यप्रदं नित्यं तं नमामि शनैश्चरम् पापक्षयं करं देवं शुभफलप्रदायकं भयशोकविनाशाय तं नमामि शनैश्चरम् सर्वबाधाविनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम् दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम् नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम् सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम् नीलवर्णं महातेजम् भक्तानुग्रहकारकम् सर्वकष्टहरं देवं तं नमामि शनैश्चरम् सर्वभयहरं देवं सर्वसम्पत्तिदायकं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम् कर्मफलप्रदं नित्यं न्यायकारि दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम् दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलगण्डधरं देवं तं नमामि
नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम् नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम् मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम् छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम् दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवेशं तं नमामि शनैश्चरम् भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम् कालदेवं महाशक्तिं सर्वदोषविनाशकं सर्वपीडाहरं देवं तं नमामि शनैश्चरम् नीलमाल्यधरं देवं भक्ताभीष्टफलप्रदं सर्वकष्टनिवारणं तं नमामि शनैश्चरम् सर्वरोगहरं देवं आयुर्बलं प्रदायकं धनधान्यप्रदं नित्यं तं नमामि शनैश्चरम् पापक्षयं करं देवं शुभफलप्रदायकं भयशोकविनाशाय तं नमामि शनैश्चरम् सर्वबाधाविनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम् दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम् नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम् सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम् नीलवर्णं महातेजं भक्तानुग्रहकारकं सर्वकष्टहरं देवं तं नमामि शनैश्चरम् सर्वभयहरं देवं सर्वसम्पत्तिदायकं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम् कर्मफलप्रदं नित्यं न्यायकारि दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम्
दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम् नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम् मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम् छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम् दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवेशं तं नमामि शनैश्चरम् भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम् कालदेव
विनाशाय तं नमामि शनैश्चरम् सर्वबाधा विनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम् दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम् नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम् सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम् नीलवर्णं महातेजम् भक्तानुग्रहकारकम् सर्वकष्टहरं देवं तं नमामि शनैश्चरम् सर्वभयहरं देवं सर्वसम्पत्तिदायकं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम् कर्मफलप्रदं नित्यं न्यायकारीं दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम् दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलगण्डधरं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम्
सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम् नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम् मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम् छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम् दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवेशं तं नमामि शनैश्चरम् भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम् कालदेवं महाशक्तिं सर्वदोषविनाशकं सर्वपीडाहरं देवं तं नमामि शनैश्चरम् नीलमाल्यधरं देवं भक्ताभीष्टफलप्रदं सर्वकष्टनिवारणं तं नमामि शनैश्चरम् सर्वरोगहरं देवं आयुर्बलं प्रदायकं धनधान्यप्रदं नित्यं तं नमामि शनैश्चरम् पापक्षयं करं देवं शुभफलप्रदायकं भयशोकविनाशाय तं नमामि शनैश्चरम् सर्वबाधाविनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम् दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम् नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम् सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम् नीलवर्णं महातेजं भक्तानुग्रहकारकम् सर्वकष्टहरं देवं तं नमामि शनैश्चरम् सर्वभयहरं देवं सर्वसम्पत्तिदायकं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम् कर्मफलप्रदं नित्यं न्यायकारीं दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम् दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम्
शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवम् मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालुं च तं नमामि शनैश्चरम् नीलाम्बरं महावीर्यं चतुर्भुजं दयापरं भक्तानां वरदं देवं तं नमामि शनैश्चरम् मन्दगत्यं महाकायं सर्वदोषहरं विभुं पापहारी महाशक्तिं तं नमामि शनैश्चरम् छायासुतं महादेवं कर्मबन्धननाशनं भयहरं करुणासिन्धुं तं नमामि शनैश्चरम् दुःखदारिद्र्यनाशाय सर्वसौभाग्यदायकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् यमाग्रजं महाघोरं सर्वकर्मफलप्रदं सूर्यनन्दनं देवेशं तं नमामि शनैश्चरम् भक्तवत्सलं महाशान्तं दुःखनाशं दयापरं नीलचक्रधरं देवं तं नमामि शनैश्चरम् कालदेवं महाशक्तिं सर्वदोषविनाशकं सर्वपीडाहरं देवं तं नमामि शनैश्चरम् नीलमाल्यधरं देवं भक्ताभीष्टफलप्रदं सर्वकष्टनिवारणं तं नमामि शनैश्चरम् सर्वरोगहरं देवं आयुर्बलं प्रदायकं धनधान्यप्रदं नित्यं तं नमामि शनैश्चरम् पापक्ष
विनाशाय तं नमामि शनैश्चरम् सर्वबाधा विनाशाय भक्तानां हितकारकं नीलवर्णं महाशक्तिं तं नमामि शनैश्चरम् कर्मबन्धननाशाय मोक्षदं परमेश्वरं सर्वपापक्षयं देवं तं नमामि शनैश्चरम् दीनबन्धुं कृपालुं च सर्वाभीष्टफलप्रदं भक्तरक्षकदेवेशं तं नमामि शनैश्चरम् नीलदीप्तिं महाशान्तं सर्वदुःखनिवारणं सर्वसौख्यप्रदं देवं तं नमामि शनैश्चरम् सर्वदोषविनाशाय धनसम्पत्तिदायकं कर्मसिद्धिप्रदं नित्यं तं नमामि शनैश्चरम् नीलवर्णं महातेजम् भक्तानुग्रहकारकम् सर्वकष्टहरं देवं तं नमामि शनैश्चरम् सर्वभयहरं देवं सर्वसम्पत्तिदायकं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम् कर्मफलप्रदं नित्यं न्यायकारीं दयापरं सर्वसौभाग्यदं देवं तं नमामि शनैश्चरम् दुःखनाशं महाशक्ति सर्वदोषहरं विभुं भक्तानां रक्षकं देवं तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं महाकायं सर्वलोकभयङ्करं शूलदण्डधरं देवं तं नमामि शनैश्चरम् सूर्यपुत्रं महातेजं छायागर्भसमुद्भवं मन्दगत्यं महादेवं तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् कालरूपं महाघोरं कर्मफलप्रदायकं दुःखनाशं कृपालं च तं नमामि शनैश्चरम् नीलाम्बरं महावीरं नीलाम्बरं महावीरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् नीलवर्णं चतुर्भुजं दण्डपाशधरं विभुं सूर्यतनयं महाभागं तं नमामि शनैश्चरम् कृष्णवर्णं